गंगातरंगरमणीयजटाकलापं गौरीनिरन्तरं वाराणसीपुरपतिं भज विश्वनाथं। सर्वेभ्यः संस्कृतसेवकेभ्यः अद्य संस्कृत दिवसोपलक्ष्ये संस्कृतं भारतम् इति संजाले यन्त्रसंजाले वा किमपि समुद्बोधनं करणीयम् इति सम्माननीय मित्रस्य मदन मोहन झा महोदयस्य डॉक्टर चंद्रकांत शुक्लस्य च आदेशः प्राप्तः। तदादेशमुदरीकृत्य भवतां सर्वेषां समक्षं किञ्चित् वक्तुमिच्छामि। मान्याः, अद्य संस्कृतदिवसः श्रावणे उपाकर्म पर्व च विद्यते। संस्कृतदिवसः किमर्थं सम्माननीयः, कथम् इयं परम्परा प्रवृत्ता, एक एव संस्कृतदिवसः किमर्थम् इत्यादयः बहवः प्रश्नाः अत्र सम्भवन्ति। अहं यावत् स्मरामि, प्रायः 45 वर्षपूर्वं भारत सर्वकारेण डॉक्टर कर्णसिंह महोदयस्य सत्प्रयत्नेन श्रावणी पर्वणि संस्कृत दिवस समायोजनस्य प्रारम्भः सञ्जातः। ततः प्रभृति अयं दिवसः सर्वस्मिन् देशे सम्मान्यते। बहुत्र संस्कृत सप्ताह, संस्कृत मासः एवं रूपेणापि अयं दिवसः सम्मान्यते। कदाचित् श्रीमतः स्वर्गतस्य अटल बिहारी महोदयस्य शासनकाले संस्कृतवर्षमपि सम्मानितम् अभूत्। तर्हि एतद् व्याजेन अस्माभिः संस्कृतस्मरणं विधीयते। संस्कृतम् इति केवलम् एका भाषैव नास्ति, अपि तु संस्कृतं भारतस्य संस्कृत्या सह सम्बद्धमस्ति। संस्कृतं विना न संस्कृतिः। अतएव संस्कृत दिवस सम्माननस्य तात्पर्यं भवति सनातनायाः भारतीयायाः संस्कृतेः सम्मानः, सभ्यतायाः सम्मानः, प्राचीनकालात् समागतः आलस्यापाकरणम्, उत्साह संचारणम् इत्यादयः अनेके भावाः अत्र संस्कृत दिवसे निगूढाः वर्तन्ते। अत्र तावत् संस्कृतं किञ्चास्य महत्त्वं भारतवर्षस्य कृते इत्यपि तावत् पूर्वं विचारणीयम्। केनापि विदुषा स्पष्टं निगदितम् अस्ति। आचार्य वासुदेव द्विवेदी महोदयेन इति वक्तुं शक्यते, विना वेदं, विना गीतां, विना रामायणीं कथां, विना कविं कालिदासं भारतं भारतं नहि। अर्थः सुस्पष्टः वर्तते। यदि अस्मिन् राष्ट्रे वेदाः न स्युः, महाभारतादयः ग्रन्थाः न स्युः, रामायणी कथा न स्यात्, कालिदासादयो वा कवयः न स्युः, तदा भारतं भारतं नहि। भारतस्य या भा वर्तते, सा भा एतेषु एव शास्त्रेषु प्रकाशते। अतएव एकेन अन्येन विदुषा
अज्ञात नामकेन नाम तस्य न स्मरामि। अतीव रमणीयम् उक्तम्। जानाति विविधा भाषाः, जानाति विविधा कलाः, किन्तु आत्मानं नैव जानाति यो न जानाति संस्कृतम्। यदि संस्कृत ज्ञानं नास्ति तर्हि आत्मज्ञानं नैव सम्भवति कदापि। यदि श्रीमद्भगवद्गीतायाः ज्ञानं नास्ति, उपनिषदां ज्ञानं नास्ति, षड्दर्शनानां ज्ञानं नास्ति, तदा आत्मज्ञानविषये नैव किञ्चित् तत्र ज्ञातुं शक्यते। अन्यानि बहूनि ज्ञानानि सन्ति यद्यपि, परन्तु तानि सर्वाणि ज्ञानानि तत्र बहिर्मुख ज्ञानानि सन्ति, आत्मकेन्द्रित ज्ञानानि न सन्ति इति सुस्पष्टं विद्यते। यावत् स्वबोधः न क्रियते, आत्मनः एव समुद्धारः नैव विधीयते, तदा अन्यस्य उद्धारः केनापि जनेन कदापि कर्तुं न शक्यते। संस्कृत भाषायां तथा विधं ज्ञान विज्ञान वैभवं सुरक्षितं विद्यते, यत् न केवलं भारतीयानां अपितु विश्वमानवानां कल्याणाय अपि तत्र सामर्थ्यं बिभरति। बहुभिः वैदेशिकैः विद्वद्भिः कथितम् अनुसंधानं विहितं संस्कृतशास्त्राणि अनुसृत्य विल्सन महोदयेन उक्तं, न जाने विद्यते किंतन माधुर्यम् अत्र संस्कृते, सर्वदैव समुन्मत्ता येन वैदेशिका वयं वैदेशिकाः। कर्मकाण्डेन सह अस्माकं संबंधो नास्ति। संस्कृतम् अधीत्य पुण्यं जायते इति विश्वासः अस्माकं नास्ति। संस्कृतम् अस्माकं भाषा वर्तते इति अस्माकं परंपरायां नास्ति। तथापि संस्कृतम् अधीत्य वैदेशिका अपि वयम् उन्मत्ताः कथं भवामः, कथं भावविह्वला भवामः इति नाहं वेद्मि। किमस्ति अत्र रहस्यं, किमस्ति तत्त्वम् इति आश्चर्यम् अनुभवति विल्सन महोदय। सर्वे जानन्त्येव गेटे महोदयेन उक्तमेव अभिज्ञानशाकुन्तलमाश्रित्य स्वर्लोक भूलोकयोः ऐश्वर्यं यदि वाञ्छसि प्रियसखे शाकुन्तलं सेव्यताम्। शोपेनहावर नामकः विद्वान् तत्र आसीत्। मया तत्र कस्मिंश्चित् गीताप्येष प्रकाशिते वेदांके तद्भूमिकायां मया तत्र दृष्टं पुस्तकम् उपलभ्यते एव। तेन शोपेनहावर महोदयेन उक्तं, यदि विश्वस्मिन् कुत्रापि चिन्तन पराकाष्ठा विद्यते तद् भारतमस्ति, तत् स्थानं। तस्मिन् भारतेपि सा संस्कृत भाषा अस्ति यत्र चिन्तन पराकाष्ठा विद्यते। संस्कृत भाषायां च वेदाः सन्ति, वेदेष्वपि उपनिषदः सन्ति। उपनिषदः एव तत्र परमोच्चं परमादर्शं तत्र प्रतिपादयन्ति। मनुष्यस्य यद् बृहत्तरं स्वरूपं भवति तद् उपनिषदि प्रकाशितं भवति। सर्वं खलु इदं ब्रह्म नेह नानास्ति किंचन, मृत्यो स मृत्युमाप्नोति य इह नानेव पश्यति। ईशावास्यमिदं सर्वं यत्किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्य स्विद्धनम्। तर्हि
एवं रूपेण बहुभिः वैदेशिकैः यैः प्राथम्येन संस्कृत विरोधार्थं संस्कृत ग्रंथेषु त्रुटि अन्वेषण पूर्वकं तत्खंडनार्थं संस्कृत भाषा अधीता तत्र कतिपये तु अतीव ते कठोर मानसाः तत्र संस्कृते दोषं प्रदर्शयामासुः, परन्तु कतिपये ये कोमल हृदयाः सज्जनाः आसन् आंग्लशासकैः प्रेरिताः अपि संस्कृतम् अधीत्य तद् विरोधं कर्तुम् अक्षमाः अभवन् इति इदानीं सर्वत्र स्पष्टं वर्तते। बहुषु ग्रन्थेषु इदानीं तत् प्रकाश्यते। मैकाले नामकस्य जनस्य शिक्षा पद्धति विषये तेन कृत प्रयत्नस्य विषये संस्कृत विनाशन कर्मणि तेन कृतानां कार्याणां प्रयत्न विषये इदानीं सर्वत्र तत्र गूगल आदिषु अपि द्रष्टुं शक्यते। तानि सर्वाणि गुप्त पत्राणि इदानीं प्रकाशितानि वर्तन्ते। भारतं पराजेतुम् अत्र स्थायी रूपेण शासनं कर्तुं च पूर्वं संस्कृतं विनाशनीयम्। संस्कृत विनाशेन अत्रत्यानां गौरव विनाशो भविष्यति। गौरवविहीनाः जनाः स्वराष्ट्र प्रेम कर्तुं समर्थाः न भविष्यन्ति। राष्ट्रविषये तेषां या श्रद्धा माता भूमि पुत्रोऽहं पृथिव्याः वन्दे भारत मातरम् अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो इत्यादि या भावनाः इत्यादयः संस्कृत भाषया शिक्ष्यन्ते, तत्र यदि विच्छेदः क्रियते तर्हि भारतवर्षम् अपि जीवनस्थलं मन्वानास्ते तथैव व्यवहरिष्यन्ति। यथा भूमि भवति गृहाणि सन्ति कुत्रापि जीवितुं शक्यते, इयं माता नास्ति, अत्र कस्यापि एकस्य अधिकारः नास्ति। एवं विधा भावाः शनैः शनैः विकासम् आप्स्यन्ति। तदा अस्माकं सर्वेषाम् अत्र राज्यं भविष्यति इति गुप्तचिन्तनम् आसीत्। परन्तु भारतीयैः तत्कालीनैः एतत् सर्वं विज्ञाय बहवः प्रयत्नाः अनुष्ठिताः। स्वामी विवेकानंद, रवीन्द्रनाथ टैगोर, अरविंद घोष, महात्मा गांधी प्रभृतिभिः तदा ते आंग्लाः प्रयत्नरताः अपि इतः गताः। तथापि तेषां या शिक्षा पद्धतिरासीत् सा साम्प्रतमपि प्रचलति। संस्कृतं भारतमूलं सदपि साम्प्रतम् उपेक्षा कारणात् तत्र मूलस्रोतसि प्रवहद् न दृश्यते इति महतः खेदस्य विषयः वर्तते। तर्हि संस्कृत दिवस सम्मान व्याजेन अस्माभिः सर्वैः संस्कृतज्ञैः संस्कृत समुपासकैः संस्कृताचार्यैः संस्कृत कविभिः संस्कृताश्रयेण जीवन धारण पोषण परायणैः जनैः चिन्तनीयं वर्तते। भारतस्य प्रगतिः कुत्र सुनिश्चिता वर्तते, भारतस्य मूले किमस्ति, कथं भारतं जगति जगद्गुरुरूपेण विश्वगुरुरूपेण वा
प्रतिष्ठां लप्स्यति इति सर्वैः अस्माभिः चिन्तनीयं वर्तते, बहु करणीयम् अस्ति। इदानीं तु यद्यपि संस्कृताश्रयेण जीवन भरण पोषण परायणानां संख्या तु बृहती संजाता साम्प्रतं भारते वर्षे। भवन्तः सर्वे जानन्त्येव कश्मीरात् कुमारीं यावत् यदि पश्यामः तर्हि लक्षाधिकाः द्विलक्षाधिकाः मन्ये अध्यापकाः आचार्याः साधवः कथावाचकाः कर्मकाण्ड सम्पादकाः जनाः सन्ति, ये संस्कृताश्रयेण जीवनं धारयन्ति। परन्तु यथा आधुनिके काले तत्र सर्व सिद्धता आवश्यकी, संचार क्षेत्रे प्रवेशः आवश्यकः, वैज्ञानिक प्रविधीनां प्रयोगः आवश्यकः। अथ च वैदेशिकः विद्वांसः किं चिन्तयन्ति, संस्कृतम् आश्रित्य अमेरिकायां किं प्रकाश्यते, यूरोप देशे किं चिन्त्यते, किं लिख्यते इत्यस्य अध्ययनपूर्वकं तत्प्रतिपादित प्रतिकूल विचाराणां निराशः अस्माभिः करणीयः वर्तते। तत्र मल्होत्रा महोदयस्य कश्चन बेटल फॉर संस्कृत किमपि अस्माभिः अवलोकितम् आङ्ग्लभाषामयं पुस्तकम् अस्ति। तत्र बहु विचारितं वर्तते। संस्कृत विरोधिनां पाश्चात्य चिन्तकानां तत्र कुटिलतायुक्त चिन्तनानि कथं प्रवर्तितानि भवन्ति, कया कया रीत्या ते तत्र विद्वत् क्षेत्रेषु विश्वमञ्चे संस्कृतं तत्र न्यूनीकर्तुं यतन्ते यतमानाः सन्ति इति तत्र निर्दिष्टं वर्तते। अस्माभिः आधुनिक संजाल ज्ञान रहितैः, आधुनिक भाषा ज्ञान रहितैः, अनुसंधान कर्म विरहितैः इतिहास ज्ञान शून्यैः एतत् कर्तुं न शक्यते। यद्यपि अस्माकं संस्कृत समाजेपि सन्ति बहवस्तथा विधाः स्वनामधन्याः विद्वांसः। यथा अहं जानामि प्रत्यक्षतः आचार्याः अभिराज राजेंद्र मिश्र महोदयाः, ये सम्पूर्णानन्दस्य कुलपतयः आसन्। तेषां व्याख्यानं तथा वैश्विकं जायते सर्वं ते ज्ञात्वा तथा प्रतिपादयन्ति, येन आधुनिकाः जनाः अपि तत्र संस्कृतं प्रति सोत्साहः जायन्ते। रामकर्ण शर्मा महोदयाः सन्ति, विश्वसम्मेलनम् आयोजयन्ति। तत्र प्रत्येकं देशे तदायोजनं विधाय जनानां तत्र परिचयं कारयन्ति। परन्तु एवं विधानां देशकाल बोध संपन्नानां विदुषां संख्या संस्कृत समाजे भूयसी न विद्यते इति वयं स्पष्टतया वक्तुं शक्नुमः। तर्हि अस्माभिः सर्वैः एतत् विचारणीयं वर्तते। इदानीं भगवतः कृपा प्रसादात् संस्कृतजनानां पार्श्वेपि धनाभावो न विद्यते, बहु धनम् अस्ति। तत्संयोजनपूर्वकं संख्यापि बृहती वर्तते, लक्षाधिकाः जनाः तत्र सन्ति, धनमपि वर्तते। सर्वकाराः अपि यत्र तत्र सहयोगार्थं समुद्युक्ताः वर्तन्ते। तर्हि अस्मिन् कालेपि यदि अस्माभिः सन्नद्धैः भूत्वा संस्कृतार्थं किमपि न क्रियते तर्हि महते
खेदाय भविष्यति महते कष्टाय भविष्यति इति सुनिश्चितं विद्यते। अस्माभिस्तु अत्र संस्कृत विश्वविद्यालय पक्षतः चातुर्वेद संस्कृत संस्थान पक्षतः गतदिवसे संस्कृत दिवसः सम्पूर्णानंद विश्वविद्यालये भव्यरूपेण समायोजितः। तत्र अस्माभिः एकः नवप्रकल्पः चिन्तितः कृतश्च। वाराणसी जनपदे नवनियुक्तानां संस्कृताध्यापकानाम् अध्यापिकानां च सर्वेषां ये नवनियुक्ताः सन्ति तेषां सर्वेषाम् अभिनन्दनम् अस्माभिः कृतम्। प्रायः 100 जनानां तत्र समूहः समुपस्थितः। कुलपति महोदयाः अपि प्रसन्नाः सञ्जाताः। पञ्चविदुषां विशेषसम्माननं कृतम्। एवं रूपेण एकस्मिन् जनपदे एव नवनियुक्तानाम् एव तत्र 100 संख्या विद्यते। प्रायशस्ते अधिकसंख्यकाः गतदिवसे उपस्थिताः। यदि सर्वे आहूताः स्युः तर्हि द्विशताधिकसंख्या नवीनानां प्राचीनानां च भविष्यति इति एकस्य जनपदस्य वार्ता वर्तते। तर्हि एवं रूपेण सर्वेषां जनपदानां तत्र यदि सर्वेक्षणं भवेत्, तत्र आधुनिकसञ्जालमाध्यमेन सर्वेषां सम्पर्कः भवेत्, तेषां सर्वेषाम् अध्यापकानां तेषाम् एव जनपदे प्रशिक्षणव्यवस्था भवेत्, शास्त्राणां तत्र संगोष्ठ्यः स्युः, संस्कृतसम्भाषणस्य काचन योजना तेषां कृते विशेषरूपेण तत्र निर्मेया। तर्हि ये अप्रशिक्षिताः अध्यापकाः कयापि पद्धत्या सेवां लब्धवन्तः तेपि तत्र प्रशिक्षणम् अवाप्य योग्याः भविष्यन्ति। यतोहि सेवा प्राप्तेः अनन्तरं ते अयोग्याः सन्ति, ते किमपि न कुर्वन्ति इति कथनं शोभनं न भविष्यति। यतोहि इदानीं ते आचार्याः संवृत्ताः, गुरवः संवृत्ताः, तर्हि तेषां मार्गदर्शनं भवेत्। तेपि इच्छन्ति एव। तर्हि तदर्थं वयं तत्र चेष्टारताः स्मः। सर्वकारोऽपि मन्ये एतस्यां दिशि सहयोगं करिष्यति। तर्हि संस्कृतदिवस इति अस्माभिः विगते वर्षे किं कृतं, संस्कृतमाश्रित्य, संस्कृतशास्त्राणि समाश्रित्य, संस्कृतभाषामाश्रित्य, संस्कृतप्रचारमाश्रित्य, संस्कृतरक्षामाश्रित्य अस्माभिः तत्र विगते वर्षे किं कृतम्, एतस्य तत्र मूल्याङ्कनं विधेयम्। अथ च आगामिनि वर्षे संस्कृतमाश्रित्य अस्माभिः किं करिष्यते, किं कर्तुम् इष्यते इति विचारः अस्माभिः धारणीयः। अग्रिमवर्षस्य कृते बहवः कथनीयविषयाः सन्ति। अत्र तावत् स्वल्पसमये नाधिकं वक्तुम् इहे। एभिरेव वचोभिः सर्वान् तत्र भवतः श्रोत्रीन्, आचार्यान्, संस्कृतसेवकान्, प्रचारकान्, भक्तान् सर्वान् सादरं नत्वा स्ववाग्व्यापारात् विरमामि। जयतु भारतं, जयतु संस्कृतं, जयतु संस्कृतदिवसः। नमो नमः।